अस्माकं तु विशिष्टाये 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 तान् निबोध द्विजोत्तम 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 नायका मम सैन्यस्य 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 संज्ञार्थं तान् ब्रवीमि ते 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 अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तम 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 नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते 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 अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तम
नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते। अस्माकं तु विशिष्टा ये तान् निबोध द्विजोत्तम। नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते।